आ कलशे देव विद्रे वरिष्ठदे उक्तेरेभ्येष वर्तते आभवाय गंगे जयमुने चैव कृष्णा गोदावरी सरस्वती कलशोदकेन प्रणवेन द्वादशवारमन्त्र्या ओम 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 कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य देवं सम्प्रोक्ष्य देवमात्मानं सम्प्रोक्ष्य असुनेते पुनरस्मा देवमात्मानं सम्प्रोक्ष्य असुनेते पुनरस्मा पुनः प्राणवेनो देववन्द्यपसे पुनरुत्ता अमृतं वै अमृतमाप प्राणानेव यथास्थानमुपयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् हरिद्रेऽस्मिन् सन्निधिं कुरु ॐ गणपतिं नमामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पदा श्रीमहागणाधिपतये नमः ॐ शुक्लां वरदरं विष्णुं दधिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये महागणाधिपतये नमः आध्यात्मं समर्पयामि आवाहयामि गजाननं भूतगणाधिदेवितं कविर्तजम्बूफलसारभक्षणम् उमासुतं योगविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं महागणाधिपतये नमः आवाहयामि आवाहनं समर्पयामि नवरत्नकृतैव सिंहासनो गजाननं गजाननं आत्मजो अनेकदो तद्भक्तानां देवं नमस्ते महागणाधिपतये नमः नवरत्नकृतैव सिंहासनं समर्पयामि अदा हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि औपचारिक स्नानम् ओम आपोहिष्टामयो भवः स्नानपूर्जेत शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि सिद्धिवृत्ते समेता महागणाधिपतये नमः औपचारिक स्नानम् ओम गंगे जमुने चैव कृष्णवेण्या च गौतमी भागीरथी विख्याता पंचगंगा प्रकीर्तिता पंचगंगा स्नानं समर्पयामि पंचामृत स्नानं समर्पयामि ओम आप्यायस्व समेतु ते विस्मृतस्व वृष्टिं भवावाचस्य संकते पंचामृत स्नानं समर्पयामि स्नानानन्तरं शुद्धोदक स्नानम् ओम आपोहिष्टामयो भवः त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं सर्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं लक्ष्मी सत्यं लक्ष्मी अवधातारम् प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं तैरे सर्वं जगदिदं तै प्रत्येति त्वं भूमिरापनलो नलो नभः त्वं चत्वारि वाक्यानि विलापनानि त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निः वायुस्त्वं सूर्यस्त्वं चन्द्रमात्मं ब्रह्मभूर्भुवः गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतः अर्थेन्द्रसितं तारेण दत्तं एतत्तव मनस्वरूपं दकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यार्चरूपं बिन्दुरुत्तररूपं नादसंधानं संविदादुन्दे तैषा गणेशी विद्या गणकर्षेण श्रुगायत्रे सिद्धा गणपतिर्गं
अभिषेकस्नानं वस्त्रम् अभिवस्त्रा सुवसनां शिवसुधिया पूयमाना अभिचन्द्रा कर्तव्येन हिरण्यां यस्तादधीनो देव श्री महागणाधिपतये नमः वस्त्रार्थं क्षणानं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापते यज्ञोपवीतं परमस्तेजः महागणाधिपतये नमः यज्ञोपवीतार्थं क्षणानं समर्पयामि गन्धं गन्धद्वारान्तरादृश्यां नित्यपुत्रां अलङ्करणार्थं दिव्यश्री चन्दनं समर्पयामि आयने देवरायणे दुर्वासरे अलङ्करणार्थं हरिद्राजोषं समर्पयामि अलङ्करणार्थं श्रीकुमारं पूजयामि अक्षतये पूजयामि ॐ गं गणपतये नमः ॐ शुभाय नमः ॐ जयगन्धाय नमः ॐ कलाय नमः ॐ गजगन्धाय नमः ॐ लम्बोदराय नमः धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ काकमुण्डाय नमः शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ अह्वाहनाय नमः ॐ उमापुत्राय नमः ॐ गौरीपुत्राय सर्वासिद्धिप्रदायकाय नमः ॐ कुमारगर्वे नमः ॐ श्रीमन्महागणाधिपतये नमः नानाविध परिमलपत्र पुष्प अक्षत पूजानि समर्पयामि ज्योतिष्मदीन् वाजादयामि ज्योतिष्कृतं वाजादयामि ज्योतिर्विदं वाजादयामि ज्योतिर्मदीन् वाजादयामि मल्मलामवन्तीन् वाजादयामि दीप्यमानान् वाजादयामि अजस्राणि प्रत्यक्षा दीपं दर्शयामि आगमात्तन्तु देवानां गमनात्तन्तु रक्षता दीपं दर्शयामि साक्षात् धूपं दर्शयामि धूपदीपानि घंटारवं ओम हिरण्यपात्रं दिव्यमंगलानीराजनं दर्शयामि उत्तर नीराजनं समर्पयामि नीराजनान्तरं समर्पयामि नमस्करोमि हर नम पार्वती तनया आदित्यादि नवग्रह देवता महामण्डपाराधनञ्चनं च करिष्ये ओम गणानां गणपतिं नमामहे कविं कवीनामुपमश्रवस्ताः ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानश्रीमन्नाथेश्वरानो श्रीमहागणाधिपतये नमः मंटप ईशान्य दिग्भागे महागणपतये नमः यथास्थानं प्रवेशयामि पशुमुद्दान विग्रह महागणाधिपतिमावाहयामि स्थापयामि पूजयामि ओम प्रणो देवी सरस्वती वाजे निर्वाचनीवती धीनामि ततः प्रणो देवी सरस्वती वाजे निर्वाचनीवती धीनाम विद्याप्रद श्री महासरस्वती मावाहयामि स्थापयामि पूजयामि ब्रह्मदेवानां पदवी कवीनां शीर्विप्राणां वैशाखाणां सेनागुप्तानागुस्मतिदेवनानां सोमग्रेवन्त्येतिरेवन् ब्रह्मांड लोकपालकमावाहयामि स्थापयामि पूजयामि सरस्वती सहित ब्रह्मांडमावाहयामि स्थापयामि पूजयामि ओम यदां वैष्णर्विचक्रमे वेदानिदते पदं समो नमस्य पागुंसरे सप्तमिव तथा पुनः यन्त्रधीरा मनसा वाचमकृता अत्र सखान् सख्यान् देवत्रैषां लक्ष्मी निहितादिवाची लक्ष्मी नारायणमावाहयामि स्थापयामि पूजयामि कद्रुद्राय प्रचेतसे वेणुस्तवाय तव्यसे ओजे वदन्तमकृते गौरी विमाय शरीराणि कक्षते एकपदे द्विपदे चतुष्पदे अष्टापदे नवपदे बभूवि सहस्राक्षराममे व्योमन् गौरी रुद्रमावाहयामि स्थापयामि पूजयामि ततः ओम जातवेदते सतवामसोमपराधीयतो नितः दिवेदः सनःपरदुर्गानि विश्वानामेव सिन्धुं दुरिताग्निः दुर्गामावाहयामि पूजयामि
सत्त्वेन रजसा वर्तमानो निवेशयन्नमृतं वचोऽन्यायेन सविता रथेन देवो यात्मानपश्यन्नो अग्निन्दोतं प्रणीमहे होतारं विश्ववेदं हस्ते कृष्णसुकृतो कातृकाय प्रचेतसे वेणुष्टमाय सव्यसे वोचेन सप्तमङ्कुदे అందరూ చెప్పండి జపా కుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం కమోరిం సర్వపాపఘ్నం ప్రణతోస్మి దివాకరం ఓం ఆదిత్యాది నవగ్రహ గ్రహ ప్రవేశ మండలే మధ్యే వర్తురాకాల మండలే సూర్యగ్రహం రక్తవర్ణం రక్తగంధం రక్తగుణం రక్తమాల్యాం భరధరం రక్తచంద్రధ్వజం పతాకాశోభితో మేరుం ప్రదక్షిణే నిర్వాణం దివ్యరథ సమారూఢం మేరుం ప్రదక్షిణే నిర్వాణం మధ్యే వర్తురాకార మండలే పద్మిని సంధ్యా ఛాయా ఉషా సమేత సవిత్రమండల మధ్యవర్తి సూర్యనారాయణం సాంగం సాయుధం సవాహం సుశక్తి శక్తి దుర్గాయవేనో సూర్యనారాయణ పూజయామి. ఓం అందరూ చెప్పండి అమ్మా. దధిశంక తుషారాభం క్షీరోదార్ణవ సంభవం నమామి శశినం శంభోః మకుటభూషణం. ఓం ఆప్యాయస్వసవేత్తే విశ్వదస్వమృష్ట్యం భావాజస్య సంగదే అప్సుమే సోమో అప్రవీనందర్ విశ్వానివేశిత అగ్నించ విశ్వసంభవామస్య విశ్వవేదీ గౌరీ వివాహల్లాదక్షత ఏకపదే ద్విపదే రాజదుష్పదే అష్టాపదే నవపదే బహుదే సహస్రాక్షరా పరమేవ్యామన్. చంద్రగ్రహం सूर्यग्रहस्य मध्ये वर्तुलाकारमण्डले सूर्यग्रहस्य आग्नेय दिग्भागे समचन्द्रस्राकारमण्डले तण्डुलधान्योपरिस्थिता व्रीहिधान्योपरिस्थिता श्वेतवर्णं श्वेतगन्धं श्वेतपत्रं श्वेतमाल्याम्बरं श्वेतच्छत्रध्वजरत्नाकादिशोभितं दिव्यरथसमारूढं मेरुम् अप्रदक्षिणे कुर्वाणं. सूर्यग्रहस्य आग्नेय दिग्भागे शशिरेखा रोहिणी समेत चन्द्रग्रहं साङ्गं सायुधं सवाहं स्वशक्ति समेतं चन्द्रग्रहमामाहयामि स्थापयामि पूजयामि. ओम धरणीगर्भ संभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमामि. ओम अग्निमूर्धा दिवक्तपुत्पदे प्रजायं अभागं